नोम यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुग्मव्यामोहतस्तडितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो रघुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो वनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनपादे चतुर्थः अङ्गपादः, साधनाध्याये चतुर्थः अङ्गपादः। तत्र प्रथमम् अधिकरणं पुरुषार्थाधिकरणं, तस्य अनुवर्तनभागः द्वितीयो वर्गः, द्वितीयञ्च सूत्रम्। शेषत्वात् पुरुषार्थवादो यथान्येष्विति जैमिनिः। तत्र जैमिनिः आचार्यः पुरुषार्थवादः शेषत्वात् इति उपपादयति। तत्र दृष्टान्तमपि दर्शयति, अन्येषु इति, यथा अन्येषु इति। नाम द्रव्यसंस्कारादिषु यथा तथा इति। द्रव्यस्य यथा संस्कारो भवति, यथा व्रीहीन् प्रोक्षति इत्यनेन प्रोक्षणरूपसंस्कारः व्रीहेः, तेन अप्रोक्षितेन व्रीहिणा कृत पुरोडाशादिभिः आहुत्यादिभिः फलावाप्तिः न भवति अथवा सम्यक् न भवति इत्यर्थः। यथा द्रव्यस्य कृते संस्कारः अनिवार्यः, तथा कर्तुः अयं संस्कारः, कर्तृसंस्कारः अयम् इति तस्य अभिप्रायः इति जैमिनिः आचार्यः। कुतः? शेषत्वात्, अङ्गत्वात् इत्यर्थः। किं शेषं? ज्ञानं। नाम ज्ञाता अयं कर्ता, उपासकः उपासनं करोति चेत्, कर्म अनुष्ठानं करोति चेत् तत्कृते फलं भवति। नाम कर्मैव प्रधानं। विद्या तु कर्तृद्वारा अङ्गभूता इत्येतत् यत् पूर्वपक्षिणाम् अभिप्रायो वर्तते, तद्विषये यशः जैमिनिः आचार्यः दृढतररूपेण विश्वस्तः वर्तते। यतोहि एषः यागादिरेव धर्मः इत्येवं रूपेण उपपादयति खलु। कर्मैव ब्रह्म, कर्मैव धर्मः। कर्मणा जायमानो धर्मः इति न। नाम धर्मो नाम पुण्यं। पुण्यं तु अनुष्ठानेन जायते। कुत्र? आत्मनि इति तु वयमपि अङ्गीकुर्मः, नैयायिकाः अपि अङ्गीकुर्वन्ति। परन्तु एते पूर्वमीमांसकाः कर्मैव धर्मः, कर्मणा जायमानो धर्मः इति न। तर्हि विद्या तु कर्मणः अङ्गरूपेण भवति। विद्या कथं कर्माङ्गं भवति? कर्म तु कार्यं खलु चेत् कर्म करोति यः कर्ता उपासकः, तत्कृते संस्कारं जनयति। ज्ञाता कर्ता अनुतिष्ठते, तेन फलं प्राप्नोति। यतः कर्मप्रधानं, विद्या तु कर्तृसंस्कारद्वारा अङ्गभूतं भवति इति पूर्वपक्षविषये विश्वस्तः अयं जैमिनिः तदीयम् अभिप्रायमपि अनूद्य दर्शयन्ति ब्रह्मसूत्रे ब्रह्मसूत्रकाराः
बादरायणाः स्वाभिप्रायं तु प्रकटयति स्पष्टरूपेण पुरुषार्थः अतः नाम विद्यातः कुतः शब्दात् ब्रह्मविदाप्नोति इत्यादि स्पष्टरूपेण शब्दस्य श्रुतेः विद्यमानत्वादिति इति बादरायणस्य स्वाभिप्रायः सिद्धान्तः। तदानीमपि एषः अनूद्य निगदति पूर्वपक्षिणाम् अभिप्रायं पुनः पुनः अपि यत् सामानाधिकरण्येन ब्रह्मणः कर्मसु कर्तृत्वरूपत्व अवगमात् सामानाधिकरण्येन तत् त्वम् इति समानविभक्तिकत्वेन रूपेण सामानाधिकरण्यम् कर्तृत्वस्वरूपं कीदृशम् इति चेत् तत्स्वरूपम् इति अवगमात् विद्यायाः कर्तृसंस्कारद्वारेण विद्या कर्तृसंस्कारद्वारा कर्मणः शेषं भवति अङ्गं भवति अतः शेषत्वात् कर्मशेषत्वात् कर्मशेषत्वात् पुरुषार्थवादः पुरुषैः अर्थ्यमानः अयं विद्यातः इति ब्रह्मविदाप्नोति परम् इत्यस्ति खलु इति चेत् ब्रह्मवित् एव परमाप्नोति इत्युक्तं खलु इति चेत् विद्यायाः कृते सः अर्थवादः विद्याविषयक अर्थवादः स्तुतिमात्रम् अर्थवादवाक्यानां तु साक्षात् प्रामाण्यं नास्ति अतः अर्थवादमात्रत्वात् अत्र एतद्वाक्यं प्रमाणरूपेण नोपादेयम् इति जैमिनिः आचार्य यद्वाक्यं परमप्रमाणरूपेण बादरायणः उपपादयति तद्वाक्यम् अर्थवादरूपेण उपादाय जैमिनिः आचार्यः प्रतिपादयति इति यथा अन्येषु द्रव्यसंस्कारादिषु तद्वाक्यं संस्कारकमेव भवति तत्तस्मात् अन्यत् किमपि प्रापकं न भवति तद्वत् कर्तृसंस्कारमेव एतत् जनयति इत्यर्थः इति जैमिनिः आचार्यः मन्यते। इतश्च विद्याकर्माङ्गं प्रबलः पूर्वपक्षः कथम् आचारदर्शनात् ब्रह्मविदाम् आचारो हि कर्मप्रधानः दृश्यते ये परं ब्रह्मवेत्तारः इत्येवं रूपेण भवन्तः लोके वदन्ति ते सर्वेपि उत्तम आचारशीलाः एव भवन्ति। आचारः इति चेत् आसमन्तात् चरति किम् अनुतिष्ठति नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि यथाशास्त्रम् आप्रातः सायं पर्यन्तं रात्रिपर्यन्तमपि स्पष्टरूपेण पूर्णरूपेण अनुतिष्ठन्त्येव आचारः एव प्रधानरूपेण वर्तते अतः कर्मैव प्रधानं कर्म प्रधानो दृश्यते। यथा अश्वपतिः केकयः ब्रह्मविदग्रेसरः यद्यपि अश्वपतिः अयं क्षत्रियः केकयः सः ब्रह्मविदग्रेसरः ब्रह्मविदां मध्ये अत्यन्तं निष्ठुरः प्रधानः तथापि सः कर्मानुष्ठाने एव निरतः प्रधानरूपेण तत्रैव भवति। लोकेपि कर्म नानुतिष्ठन्ति इत्येवं रूपेण भवति चेत् तेषां किमस्ति नित्यजीवनमपि न भवति अतः कर्मैव प्रधानमिति लोकेपि दृश्यते। लोकरूढ्यनुगुणत्वेन रूपेणैव एते क्षत्रियाः अपि ब्रह्मवेत्तारः कर्मप्रधानाः एव दृश्यन्ते। यक्ष्यमाणो ह वै भगवन्तोऽहमस्मि स्पष्टरूपेण वदति सः अहं यक्ष्यमाणः भगवन्तः अस्मि नाम भगवत्स्वरूपः अहमस्मि। कथं यक्ष्यमाणः नाम यागं कुर्वाणः नाम कर्म कुर्वाणः एव। यदि कर्म न करोति सः वस्तुतः भगवानपि न भवति नाम ब्रह्मवेत्तापि न भवति। ब्रह्मवेतृत्वात् स्वयं ब्रह्म जानाति अतः स्वयं भगवान् भवति
स्वयं ब्रह्मैव भवति ब्रह्मवेद ब्रह्मैव भवति इति खलु वाक्यम् अतः यक्ष्यमाणः हवै यक्ष्यमाणः एव भवति यतः आचारः एव प्रधानः कर्मानुष्ठानं प्रधानम् अतः कर्मणः एव प्राधान्यात् कर्म विद्या कर्मांगं भवति कर्म तु विद्यायाः अङ्गम् इत्येवं रूपेण यत् बादरायणस्य उपपादनं वर्तते तत् अङ्गीकर्तुं न शक्यते इति पूर्वपक्षिणां पुनरपि अयम् अभिप्रायः गीतापि निर्वक्ति कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः सिद्धिमास्थिताः सम्यक् सिद्धिम् आस्थिताः केन कर्मणा एव के जनकादयः अपि ब्रह्मविद्यग्रेसराः कर्मणा एव सिद्धिं प्राप्ताः अतः कर्मैव प्रधानम् इति च स्मर्यते लिंगमिदं प्राप्तिरुच्यतामित्यत्राह इदं तु लिंगं हेतुः श्रुतिः अपि अभूत् लिंगम् अभूत् तर्हि प्राप्तिः ब्रह्मवित् ब्रह्मैव भवति इत्यस्ति खलु तद्वत् कर्मानुष्ठाता प्राप्नोति परमपुरुषार्थं भगवन्तं परमपुरुषम् इत्यस्य कृते प्रमाणं किमपि दर्शनीयं खलु तद्विषये श्रुतेः अपि तच्छ्रुतेः यदेव विद्यया करोति इत्यादिकायाः श्रुतेः विद्यायाः कर्माङ्गत्वमवगम्यते तदपि ब्रह्मवेद ब्रह्मैव भवति इत्युक्तं खलु तद्वत् विद्या इत्याकारिका या वर्तते ते तया करोति अनुतिष्ठति विद्यया करोति किं करोति कर्म करोति तर्हि करणमेव प्रधानं किं करणं कर्मकरणं कर्मानुष्ठानमेव प्रधानं तत्कृते विद्या तु शेषभूतम् इति तु स्पष्टरूपेण श्रुतिरपि तत्रैव वर्तते अतः विद्यायाः कर्माङ्गत्वं तत्रापि अवगम्यते न च दुर्बलेन प्रकरणेन श्रुतिः अस्तु प्रकरणं तु अस्ति तदपेक्षया इयं तु श्रुतिः प्रकरणं तु उद्गीतप्रकरणम् अतः प्रकरणं तु उद्गीतप्रकरणं तत्तु उद्गीतप्रकरणं तु दुर्बलं दुर्बलेन प्रकरणेन श्रुतिः विद्यासामान्यविषयः उद्गीतोपासनविशेषे व्यवस्थाप्यते अतः उद्गीतोपासनविशेषे एव तद्भवति श्रुतिः प्रकरणं तु यद्यपि उद्गीतप्रकरणं परन्तु श्रुतिः प्रधाना भवति अतः दुर्बलेन प्रकरणेन श्रुतिः विजृम्भिता भवति अतः विद्यासामान्यविषयः एव उद्गीतोपासन विद्यासामान्यविषये विद्यमाना एषा श्रुतिः उपासनेऽपि व्यवस्थाप्यते प्रकरणम् इत्याकारकं दुर्बलं श्रुतिः एव प्रधाना श्रुत्या सर्वासां कृते एतत् समानरूपेण उच्यते यदेव विद्यया करोति यदेव विद्यया करोति इत्येवं रूपेणैव उक्तं केवलम् उद्गीतप्रकरणे इत्येवं रूपेण उपपादितुं किमपि तत्र प्रमाणं नास्ति वाक्यं तत्प्रकरणे वर्तते परन्तु तद्वाक्यं सामान्यरूपेण शासनं करोति सामान्यरूपेण शासनं यत् करोति तस्य वाक्यस्य उद्गीतप्रकरणेऽपि अन्वयः कुतः तत्प्रकरणपठितत्वात् अतः श्रुतिः प्रबला प्रकरणं तु दुर्बलम् अतः दुर्बलस्य कृते अपि एतस्य प्रमाणरूपेण ग्रहणमिति किमर्थं न भवितुमर्हति अतः श्रुत्यापि एतदेव व्यवस्थापितं भवति भवन्तस्तु कथयन्ति श्रुत्या तु एतद्व्यवस्थापितं न प्रकरणं तु तत् श्रुतिप्रकरणम् इत्याका श्रुतिवाक्यं तु तत्प्रकरणे पठितत्वात् केवलं तत्प्रकरणे एव अन्वेति इत्येवं रूपेण उपपादयन्ति तदपि अङ्गीकुर्मः परन्तु श्रुत्या एव तु एतदेव
उपपाद्यते नाम विद्या इत्याकारिका अंगभूता इत्येव उपपादने प्रमाणं भवति इत्यर्थः। एवं समन्वारम्भणात् तं विद्याकर्मणि समन्वारभेते इति विद्याकर्मणोः एकस्मिन् पुरुषे साहित्यञ्च विद्यायाः कर्माङ्गत्वे सत्येव भवति। यदि विद्या कर्मणः अंगं भवति तदानीमेव एतयोः द्वयोः अपि साहित्यं सह भावः एकस्मिन् पुरुषे एकस्मिन् कर्तरि एकस्मिन् अनुष्ठातरि एकस्मिन् उपासके संभवति इत्यर्थः। एकस्मिन्नेव उपासके विद्यापि भवेत् कर्मापि भवेत्। यदि कर्मणः विद्या अंगं भवति तदानीमेव उभयमपि समन्वितं भवति। अन्यथा तयोः द्वयोः अपि एकस्मिन् कर्तरि स्थितिः अवस्थानम् इत्येतदपि न संभवितुमर्हति। कथं ज्ञायते? श्रुतिरेव वक्ति तं विद्याकर्मणि समन्वारभेते। यः अयम् उपासकः वर्तते सः तदुभयमपि आरम्भं करोति। विद्यामपि नाम ज्ञानार्थमपि प्रवृत्तो भवति। ज्ञानार्थं प्रवृत्तो भवति इति कृत्वा कर्म न परित्यजति। कर्म परित्यजति चेत् ज्ञानमपि न उपयोगाय कल्पते। एतदेव खलु अस्मत्कृतेपि अनूचान परम्परायाम् उपदेशादिकमपि कृत्वा अस्मान् प्रेरयन्ति। यावत्पर्यन्तं नित्यनैमित्तिकादिकर्मादिकं नानुतिष्ठति, संध्योपासनं न करोति, तावत्पर्यन्तं तत्कृते वेदोपदेशमेव उपनिषदुपदेशमेव न कुर्वन्ति, मूलाभ्यासमेव न कारयन्ति। यावता मूलाभ्यासः एव न भवति तावता अध्ययनं तु न भवति। अतः कर्मैव प्रधानं, प्रधानभूतकर्म आधारेणैव विद्यायाः अपि आरम्भो भवति। अतः विद्या यदा कर्मणः अंगं भवति तदानीमेव विद्याकर्मणि समन्वारभेते इत्याकारकं यत् वाक्यं वर्तते तदाधारेण तयोः द्वयोः अपि विद्याकर्मणोः उभयोः अपि एकनिष्ठत्वम्, एककर्तृनिष्ठत्वम्, एक उपासके वृत्तित्वं संभवति। अन्यथा तु न संभवत्येव। यदि कर्म विद्यायाः अंगं भवति तर्हि ज्ञात्वा करोति, ज्ञात्वा करोति चेत् न करोत्येव। ये परं कृत्वा ज्ञातुं प्रवृत्ताः भवन्ति ते कुर्वन्ति, लोकेपि पश्यन्तु। वयं किमर्थं किं वदन्ति? कुर्वन् गच्छतु सर्वं ज्ञातं भवति इत्येव खलु वदामः अनुष्ठानसन्दर्भे। अस्य कोऽर्थः, एतत् किमर्थं कर्तव्यम् इत्यादिरूपेण विवक्षया प्रश्नं करोति चेदपि तत्कृते आचारशीलाः पूर्वजाः किमुत्तरं यच्छन्ति? कुर्वन् भवतु, स्वयमेव अग्रे ज्ञास्यति, ज्ञातुं शक्नोति भवान् इत्येव खलु वदन्ति। तर्हि कोऽर्थः? अनुष्ठानं प्रधानं, विद्या तु अंगभूता इत्येव ज्ञायते। अतः कर्मांगत्वं वर्तते, विद्यायाः कर्मांगत्वम् इत्यङ्गीक्रियते चेदेव विद्याकर्मणि समारभेते इति तयोः द्वयोः अपि एकस्मिन् पुरुषे वृत्तित्वम्, अनुष्ठातरि वृत्तित्वमपि साहित्यमपि संभवति इत्यभिप्रायः। तद्वतो विधानात् विद्यावतः कर्म विधानाच्च विद्याकर्माङ्गम्। यः जानाति, ज्ञातुं प्रवृत्तो भवति, तत्कृते एव विद्यकर्मणः विधानं कुर्वन्ति। यः ज्ञातुं प्रवृत्तो भवति तर्हि कोऽर्थः? एतत् कृते वयं कर्म उपदेशं कुर्मः, कुतः? सः ज्ञातुं समर्थो वर्तते। अतः किं ज्ञायते? विद्या इत्याकारिका कर्मणः अंगम् इत्येतत् स्पष्टरूपेण ज्ञायते। विद्यावतः कर्म विधानात् विद्याकर्माङ्गम् कथं ज्ञायते?
आचार्यकुलाद्वेदमधीत्य अभिसमावृत्य यथा विधानं गुरोः कर्मातिशेषेण अभिसमावृत्य कुटुम्बे इत्यादिना। आचार्यकुलात् वेदमधीत्य अध्ययनं कृत्वा समागच्छति, तदानीं तत्कृते किं कुर्वन्ति? समावर्तन संस्कारादिकं कृत्वा कर्मणि योजयन्ति। कर्म स्वीकृतम् अनुष्ठातुम्, अतः तत्कृते साह्यादिकम् अपेक्षितम्, तदर्थं गार्हस्थ्यं प्रविशति। एवञ्च अन्येषां सर्वेषां कुटुम्बिजनानां समाजे वृद्धानां च सर्वेषां मध्ये स्थित्वा तत्सर्वं विधानादिकम् अवगच्छन् अग्रे सरति। तर्हि विद्या पूर्वाङ्गभूता। किं कस्य कृते? कर्मानुष्ठानस्य कृते। स्पष्टरूपेण श्रुतेव वक्ति पश्यन्तु। यथा विधानं गुरोः, यत् गुरुः यथा विधिमकरोत् आदेशमकरोत् तदनुसृत्यैव कर्मातिशेषेण अभिसमावृत्य कुटुम्बे शुचौ देशे एकस्मिन् स्थाने स्थित्वा अनुष्ठानं करोति, ज्ञात्वा अनुष्ठानं करोति, अधीत्य अनुष्ठानं करोति। अधीतिः ज्ञानं पूर्वाङ्गरूपेण विद्यमानम्, अतः विद्याकर्माङ्गम् इति अत्यन्तं प्रबलः पूर्वपक्षः। यतोहि पूर्वपक्षिणः एते पूर्वमीमांसकाः, आचार्यः जैमिनिः, स तु कर्मैव प्रधानम् इत्येवं रूपेण उपपादयति, कर्म ब्रह्म इत्येवं रूपेण अपि उपपादयति। अतः कर्मणः प्रधानत्वात् तस्मादेव पुरुषार्थः, अतः विद्या तु कर्मणः अङ्गमेव भवति इत्यादिना। अध्ययनवतः कर्माणि विदधत्, अध्ययनवतः कर्माणि विधानं करोति। अध्ययनं कृत्वा आगतवान्, तदनन्तरमेव तत्कृते कुटुम्बे स्थित्वा तत्कृते कर्मादीनाम् उपदेशं करोति। नाम तत्र समावर्तनादि संस्कारानन्तरमेव तत्कृते अग्नि शाश्वतरूपेण अग्निप्रदानं, तादृशस्य अग्नेः संरक्षणविधानम्, एवञ्च त्रेताग्निपरिकल्पनं, तदर्थं यागशालानिर्माणं, तत्र शाश्वतरूपेण अग्नेः परिरक्षणं, तद्रक्षणपुरस्सरं दर्शपूर्णमासादीनाम् इष्टीनाम् अनुष्ठानप्रकारादिकं सर्वम् अग्रे उपदिशति। अधीत्य आगतस्य कृते एव, अनधीतस्य कृते उपदेशं करोति चेदपि प्रयोजनं नास्ति, सः कर्म अनुष्ठातुमेव न प्रभवति। कुतः? ज्ञानाभावात्। जानाति चेदेव खलु कर्तुं शक्नोति। यथा मन्त्रभागं जानाति, स एव अनुष्ठाने स्वीयां श्रद्धामपि प्रदर्श्य अग्रे सर्तुं शक्नोति। अस्य मन्त्रस्य कुत्र उपयोगः, अस्य अनुशासनस्य कथं सङ्ग्रहः, अत्र उक्तस्य सामग्रीविशेषस्य कुत्र अन्वयः, एषा देवता कुत्र भवति, अस्याः उपासनं कथं भवति इत्यादिरूपेण च जिज्ञासया प्रवृत्तो भूत्वा सः ज्ञाता एव कर्मणि निरतो भवति। अतः कर्म प्रधानं विद्या तु अङ्गभूता एव। अध्ययनस्य विद्यावतः एव कर्माणि विदधाति, विद्यावतः एव कर्माणि विदधाति इत्यवगम्यते। विद्यावान् यः, अधीत्य समागतवान् यः, तत्कृते एव कर्माणि विदधाति। अत एव यः अध्ययनं न कृतवान् सः वेदविदेव न, वैदिकः एव न, अवैदिकः अनुष्ठानं कथं कर्तुं प्रभवति? स्वयमपि कर्तुं न प्रभवति, अन्यं कारयितुं च तु सर्वथा सः योग्य एव न भवति। नियमात्, श्रुतिरेव नियमं करोति। पश्यतु किमिति नियमं करोति।
स्वीय जीवन पर्यन्तमपि कर्म अनुष्ठेयमित्येवं रूपेण एव नियमं करोति। जीवनान्तपर्यन्तं ज्ञातव्यम् इत्येवं रूपेण न वदति, उपासनं कर्तव्यमिति न वदति। जीवितुम् इच्छेत् जीवनं कर्तव्यमिति इत्यपि न, जीवनं कर्तुम् इच्छामपि कुर्वन्नेव कुर्यात्। अतः स्पष्टयति जिजीविषेत् शतकं समाः किं कृत्वा कुर्वन्नेवेह कर्माणि, कर्माणि कुर्वन्नेव जिजीविषेत्, जानन्नेव जिजीविषेत् इति नोक्तम्। उपासनं कुर्वन्नेव जिजीविषेत् इत्यपि नोक्तम्। शतं समाः इति प्रायिकवचनं। प्रायः शतसंवत्सरपर्यन्तं तु एते जीवनं कुर्वन्ति जीवन्ति मनुष्याः। अतः तत्र एवं रूपेण शतं समाः इत्युक्तम्। शतादधिकमपि केचन जीवेयुः, शतात् पूर्वमपि केचन गच्छेयुः। अतः शतं समाः जिजीविषेत् इति आत्मविदाम् आयुषः कर्मसु नियमदर्शनात्। आत्मविदाम् आयुषः, आयुष्यपूर्णेषु किमुक्तम् चेत् कर्मैव विहितम्। कर्मणि नियमः, ज्ञाने नियमः नास्ति। नियमदर्शनाच्च कर्मणः एव पुरुषार्थः, नाम कर्मणः परस्तादेव पुरुषार्थः, परमपुरुषार्थः ब्रह्मप्राप्तिः न विद्यातः इति स्फुटम् अवगम्यते। अतश्च विद्याकर्माङ्गम् इत्येवं रूपेण पुनरपि पूर्वपक्षिणां जैमिनि आचार्याणां प्रबले आक्षेपे प्राप्ते वदति अधिकोपदेशात्तु बादरायणस्यैवं तद्दर्शनात्। अधिकोपदेशात्तु तु शब्दः व्यावर्तकः। कस्य पक्षस्य? जैमिनि आचार्यस्य पक्षस्य। नाम विद्यातः एव कर्माङ्गमेव विद्या, कर्माङ्गविद्यातः एव नै विद्याङ्गकर्म कर्मणः परस्तादेव पुरुषार्थः न विद्यातः पुरुषार्थः इत्येवं रूपेण योऽयं पक्षः जैमिनेः आचार्यस्य तस्य पक्षस्य व्यावृत्तिं निराकरणं दूरीकरणं द्योतयति प्रकाशयति तु शब्दः। कुतः? व्यावृत्तः बादरायणस्यैवं विद्यातः फलम् इति मतं। कस्य मतं? बादरायणस्य यत् मतं वर्तते तस्य मतात् अयं पक्षः व्यावृत्तः। किं बादरायणस्य मतं? विद्यातः फलम् इति मतं। विद्यातः एव फलं पुरुषार्थः मोक्षः इति यत् मतं वर्तते तस्य मतस्य आधारेण अयं पक्षः व्यावृत्तः। बादरायणस्य विद्यातः फलम् इति मतं कुतः? तद्दर्शनात्, तस्य दर्शनात्। विद्यातः एव फलम् इति दर्शनात्, ज्ञानादेव मोक्षः इति श्रुतौ प्रत्यक्षरूपेण दर्शनात्। नाम श्रुतौ साक्षात् शब्दस्य विद्यमानत्वादित्यर्थः। अधिकोपदेशात् कर्मकर्तुः प्रत्यगात्मनः अधिकस्य अर्थान्तरभूतस्य वेद्यस्य अधिकस्य वेद्यस्य
वेदनभूत विद्यायाः फलसाधनत्वोपदेशात् वेद्यस्य नाम परमपुरुषस्य अवाप्तौ प्राप्तौ ब्रह्म प्राप्तौ साधनं किं विद्या वेदनभूत विद्या विद्या कीदृशी वेदनस्वरूप ज्ञानस्वरूप उपासनस्वरूप नाम उपासनरूप विद्यायाः एव फलं प्रति साधनत्वं ब्रह्म प्राप्तिरूप परमपुरुषार्थ रूपः परमपुरुषार्थाख्यः यः फलविशेषः वर्तते तत्कृते साधनभूतः भवति अयम् फलसाधनत्वेन रूपेण उपदेशात् कस्य वेद्यस्य वेद्यः कः वेत्ता यो वर्तते जीवः तस्मात् अर्थान्तरभूतः वेत्ता यो वर्तते जीवः तस्मात् अर्थान्तरभूतः तदेव दर्शयन्ति प्रत्यगात्मनो अधिकस्य प्रत्यगात्मापेक्षया अधिकस्यैव वेद्यस्य प्राप्यरूपेण उपदेशात् अधिकस्यैव अर्थान्तरभूतस्य उपदेशात् किमिति उपदेशात् वेद्यस्य अवाप्तौ साधनरूपेण उपदेशात् कस्य उपासनस्य ज्ञानस्य विद्यायाः तैवरति वेदनभूत विद्यायाः फलसाधनत्वम् उपदिश्यते श्रुतिः वक्ति तद्दर्शनात् दृश्यते च वेदान्तवाक्ये अधिकविषयत्वं विद्यायाः अधिकविषयत्वम् उपपाद्यते श्रुतौ विद्या प्रत्यगात्मापेक्षया अधिकः अर्थान्तरभूतः भिन्नः उत्कृष्टः एवमेव हि तदैक्षत बहुस्यां प्रजायेय सोकामयता बहुस्यां प्रजायेय इत्यादिषु बहुभवन संकल्पपूर्वक सृष्ट्यादेः कर्तुः सर्वेश्वरस्य अखिलहेय प्रत्यनीकस्य वेद्यस्य विद्या ब्रह्म प्राप्ति फलाय विधीयते स्वरूपस्य इत्यपि तस्य कृते विशेषः सः परमपुरुषः सृष्टेः आदौ अकामयता अचिन्तयत इच्छावकुरुत किमिति बहुस्यां प्रजायेय न अहमेव बहुभवेयं चिदचिदात्मक प्रपंचरूपेण बहुभवेयम् इति संकल्पमकरोत् यतोहि सः सत्यसंकल्पः यत् संकल्पयति तद् भवति करोत्यपि सः बहुस्यां प्रजायेय इति स्वयं अहं बहुभवामि इति बहुभवन संकल्पं कृत्वा चिरचिदात्मकं प्रपंचं सृजति अतः एषा सृष्टिः सामान्य सृष्टिः न संकल्पपूर्विका सृष्टिः वयमपि यदा संकल्पपूर्वकं किमपि कुर्मः तदानीं तत् कार्यं सम्पन्नं भवति
संकल्पं कर्तव्यमिति चेत् तदानीं तत्कृते यद्यद् पूर्वाङ्गादिकं वर्तते तत्सर्वं कृत्वा यद्यद् उत्तराङ्गादिकं वर्तते तदपि कर्तुं व्यवस्थादिकं कृत्वा एव सः अनुष्ठानार्थं प्रवृत्तो भवति। यदा च एवं रूपेण वयं कुर्मः तदानीं कार्यं सेत्स्यतेऽपि पूर्णमपि भवति। संकल्पितं पूर्णं भवेत्, अतः मध्ये केऽपि विघ्नाः अपि न भवेयुः इति विश्वक्सेनाराधनादि पुरस्सरमपि कुर्मः। प्रतिबन्धनिवृत्त्यर्थमपि आराधनादिकं कृत्वा कुर्मः, संकल्पपूर्वकं कुर्मः, अतः सेत्स्यति। परमात्मा तु परमपुरुषः सत्यसङ्कल्पः, सः संकल्पमनुतिष्ठति इति चेत् तत् कार्यं पूर्णतां प्राप्नोत्येव भवत्येव। अतः संकल्पपूर्वकं करोति जगत्सृष्टिं, संकल्पपूर्वकं करोति, अतः सत्यसंकल्पेन तेन जगत् सृष्ट्यादिकं यत् विहितं तत् सार्थकं भवति। नाम जगदन्तर्गतानाम् असंख्य चेतनानां कृते परमभाग्याय सौभाग्याय कल्पते प्रपञ्चसृष्टिः। संकल्पपूर्वकं सदुद्देशेन यत्किमपि करोति चेत् तत् भाग्याय एव भवति, मङ्गलाय एव भवति, विश्वकल्याणाय भवति। अतः बहुभवन संकल्पपूर्वकं येषः कर्तुं प्रवृत्तो भवति। कुत्र अस्ति वाक्यम्? सोकामयता बहुस्यां प्रजायेया इत्यादिषु बहुभवन संकल्पपूर्वक सृष्ट्यादेः कर्तुः सर्वेश्वरस्य, कर्तायं सर्वेश्वरः, कहायं करणाधिपाधिपः, करणानां योऽयम् अधिपः जीवः तस्यापि अयम् अधिपः। सः करणाधिपाधिपः अनवधिकाधिय आनन्दैकस्वरूपः परमपुरुषः, तस्य प्राप्तिः ब्रह्म प्राप्तिः। वेद्यस्य ब्रह्म तत्त्वस्य प्राप्तौ साधनं किं भवति चेत् विद्या भवति। कुतः ब्रह्मवित् आप्नोति परम् इत्युक्तम्। ब्रह्मोपासकः परमाप्नोति, कर्मानुष्ठाता परमाप्नोति इति नोक्तम्। अतः श्रुतेः बलेन, दर्शनबलेन, साक्षात् श्रुतेः बलेन ज्ञानमेव प्रधानम्। किमर्थम् अत्र भूयस्त्वं दृष्टं? कुत्र? परमात्मनः अपेक्षया, जीवात्मापेक्षया अधिकः अयम्। अधिकः भवतु, अत्र विषयः नाम जीवात्मकपेक्षया परमात्मा अधिकः इति। अतः अधिकस्य एतस्य बलेनैव एषः जाने, यतोहि एतस्यापि सृष्टिः तस्मादेव अभूत्। अत्र विषयः कर्माङ्गतया कर्माङ्गभूता विद्या इति वा? न, कर्माङ्गभूता विद्या इत्येवं रूपेण पूर्वपक्षिणाम् आशयः। तदानीम् एषः बादरायणः ज्ञानादेव मोक्षः, कर्म तु ज्ञानस्य कृते अङ्गं भवति इति वक्तव्यम्। तदानीं जीवः अयं यो वर्तते तदपेक्षया अयम् अधिकः परमात्मा, तस्य प्राप्त्यर्थं एषः प्रवृत्तो भवति। तस्य प्राप्त्यर्थं एषः उपासकः प्रवृत्तो भवति।
एतस्य उपासकस्यापि सृष्टिं कः करोति चेत् सः तस्य ज्ञानं यशः अवाप्नोति। तस्य ज्ञानं यशः अवाप्नोति चेत् सः कः एतस्यापेक्षया सर्वथा अधिकः। एतस्यापेक्षया एव अधिकः चेत् यत् नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलं च लोके कर्मादिकं सृष्टं तदपि तस्मादेव अभूत्। तेपि भूयस्त्वम् अङ्गीकरोति। कस्य? परमात्मनः अपेक्षया जीवः अधिकः इति तु नाङ्गीकुर्वन्ति। देवता तु केवलम् अङ्गं खलु, तेषां कृते कर्मैव प्रधानम्। देवता एवञ्च द्रव्यम् उभयमपि अङ्गभूतमेव भवति। अतः स्पष्टरूपेण एतत् सर्वमपि तत् सृष्टं सर्वं तस्मात् अधिकं। कर्म एव ब्रह्म इति कर्मैव ब्रह्म। अतः यागादिरेव धर्मः। सत्यम् एवम्। अतः भूयस्त्वं दृष्टं एवं भूयस्त्वं यत् उपपादितं तत् अस्माभिः आलोकनीयम्। अतः स्पष्टयति कर्तुः सर्वेश्वरस्य करणाधिपाधिपस्य अनवधिकातिशयानन्दैकस्वरूपस्य एतस्य हेयप्रत्यनीकः अयं कल्याणगुणाकरः अयम् इत्यादिकं तु ते नाङ्गीकुर्वन्ति खलु, न वदन्त्येव खलु। तादृशरूपेण विद्यमानस्य एतस्य वेद्यस्य तस्य कृते ब्रह्मप्राप्तिफलाय नाम तस्य प्राप्तिफलाय विद्या विधीयते। ब्रह्मवित् ब्रह्मैव भवति इत्येवं रूपेण ब्रह्मवेत्ता एव ब्रह्म भवति नाम ब्रह्म प्राप्नोति इति ज्ञानमेव प्रधानरूपेण तत्र उपपाद्यते। नाम उपासनमेव ज्ञानमिति चेत् तत् उपासनरूपं ज्ञानम्। उपासनं तु तैलधारावदविच्छिन्नस्मृतिसन्ततिरूपम् आप्रयाणात् इत्यादिकं तु सर्वं तु अग्रे उपपाद्यते, उपपादयिष्यते। तर्हि विद्या तु प्रधाना इत्यभूत्। कर्म न प्रधानं, कर्म तु अङ्गभूतं। कुतः? वेद्यात् तस्मात् तत् सृष्टं कस्य कृते? एतस्य कृते अनुष्ठानार्थं। किम् अनुष्ठानम्? अनुष्ठानेन किं भवति एतस्य कृते चेत् तदपि उक्तं। किं? विद्यया अमृतमश्नुते। तत्पूर्वम् अविद्यया मृत्युं तीर्त्वा अविद्या कर्म संज्ञान्य अविद्यया कर्मणा मृत्युं तरति पापविमोकः भवति। तदानीमेव एषः विद्यायाः कृते अधिकारी भवति। अधिकृताधिकारी विद्यावान् ब्रह्म प्राप्नोति। अतः कर्म इत्याकारकं तु विद्यायाः एव अङ्गं भवति। अतः विद्यायाः एव प्राधान्यं। ब्रह्मविदाम् आचारदर्शनं तुल्यं। विद्यायाः प्रधानत्वेपि ब्रह्मविदाम् आचारदर्शनं तुल्यं कर्मणाम् अनाचारदर्शनमपि अस्ति इत्यर्थः। ब्रह्मविदाम् आचारदर्शनं तु तुल्यं समानम्। एते आचारम् अनुष्ठानम् इत्याकारकस्य कृते प्राधान्यं यच्छन्ति चेदपि विद्यायाः कृते एव प्राधान्यं यच्छन्ति। ज्ञाता कर्मणाम् अनाचारदर्शनमप्यस्ति। कर्मणाम् आचारमेव प्रधानरूपेण कृत्वा तत्रैव प्रवृत्ताः भवन्ति विद्यावन्तः ब्रह्मविदः इत्येवं रूपेणापि नास्ति। ते उपासने प्रवृत्तिः यावता भवेत् तावत्पर्यन्तमेव तत्र भारं यच्छन्ति। तत्परन्तु विद्यायामेव निरताः भवन्ति। कर्म इत्याकारकं तु सर्वथा अल्पमेव भवति। यावदपेक्षितं तावदेव अनुतिष्ठन्ति इत्यर्थः।
अतः ते अनाचारशीलाः इत्येवं रूपेण तु नास्ति लोके। ऋषयः कावशेयाः किमर्था वयमध्येष्यामहे किमर्था वयं वक्ष्यामहे। ऋषयः क्रान्तदर्शिनः साक्षात्कारशीलाः तदानीं वदन्ति वयम् अस्माकं कृते एतदध्ययनं किमर्थम् एतत् यागादिकं किमर्थम् अस्मत्कृते तु दर्शनमेव अभूत् खलु नाम दर्शनशीलाः वयं तर्हि वयं पुनः साधनभूत अध्ययनेपि प्रवृत्ताः न भवामः नाम उच्चारण अनुच्चारणकर्मणि निरताः न भवामः यागादिषु होमादिषु यज्ञयागादिषु दानादिष्वपि प्रवृत्ताः न भवामः साक्षात् उपासने लीनाः भवामः। कुतः ऋषयः क्रान्तस्य दर्शिनः इमे इत्यादौ कर्मानुष्ठानदर्शनं तु फलाभिसन्धिरहितस्य कर्मणो विद्याङ्गत्वम्। कर्म इत्याकारकं विद्यायाः कृते अङ्गं भवति परन्तु तत्कर्म कीदृशं कर्म इति चेत् फलाभिसन्धिरहितं कर्म फलाभिसन्ध्याकृतं कर्म भवति चेत् तत् पुनः बन्धाय कल्पते। तत्तु स्पष्टरूपेण उपपादितमेव। कर्मणः विद्याङ्गत्वात् त्यागस्तु फलाभिसन्धियुक्तस्य विद्याविरोधित्वात्। कुर्वन्नेवेह कर्माणि जिजीविषेच्छतकुं समाः इत्येवं रूपेण उक्तम्। कर्मत्यागो भवति इति इत्युक्तं खलु चेत् कर्मत्यागः चेत् कर्मणः त्यागो न भवति कर्मणः फलत्यागः भवति। अत एव गीतायां मध्ये एव प्रथमतः कर्मयोगम् उक्त्वा ज्ञानयोगम् अनन्तरमेव ज्ञानयोगः इत्येवं रूपेण उच्यते। विद्याङ्गभूत नाम ज्ञानयोगभूत कर्मयोग। ज्ञानयोगस्य कृते एव अङ्गभूता अङ्गभूतः कर्मयोगः। अतः तत् कर्मयोगः ज्ञानस्य कृते अङ्गं कदा भवति इति चेत् तत् कर्म ज्ञानेन पूर्णरूपेण सम्प्लावितं भवति चेत्। कथं सम्प्लावितं भवति फलाभिसन्धिरहितभावेन अनुष्ठितं चेत् तत् कर्म इत्याकारकं ज्ञानेन परिपुष्टं भवति। ज्ञानेन परिपुष्टं यत् कर्म वर्तते तत् कर्मणा एव एतस्य कृते यत् विद्यायाः परस्तात् फलसम्पादकं भवति इत्यर्थः। अतः फलसम्पादने कर्म इत्याकारकं नाम फलाभिसन्धिरहितं कर्म इत्याकारकम् अङ्गमेव भवति इत्येवं रूपेण स्फुटम् अवगतं भवति। अतः विद्याविरोधित्वात् फलाभिसन्धियुक्तस्यैव त्यागः। कर्मणः त्यागः इति चेत् कर्म परित्यज्य इति चेत् कोऽर्थः फलाभिसन्धिरहितस्यैव त्यागः नाम फलाभिसन्धियुक्तस्य त्यागः फलाभिसन्धिरहितस्य अनुष्ठानम् इत्यर्थः इति। फलाभिसन्धियुक्तं किमर्थं त्याज्यं भवति इति चेत् तत् विरोधी भवति विद्याविरोधी। अतः असार्वत्रिकी एवञ्च यदेव विद्यया करोति इत्युक्तं खलु तत् सार्वत्रिकी अपि न केवलं तत्प्रकरणाधारेण प्रसिद्धवत् निर्देशात् तत्कर्मणि एव नाम उद्गीतविद्यायाः एव प्रकरणे पठितत्वात् तत्कृते एव भवति। यदेव विद्यया करोति इति श्रुतिः सर्वविद्यायाः कर्माङ्गत्वं विदधति इत्येतत् असङ्गतं। सर्वविद्यायाः विद्याङ्गत्वं वदति इति सङ्गतं न भवति। अत्र विद्या शब्दाभिहिता तु न सार्वत्रिकी यदेव विद्यया करोति इति सार्वत्रिकी न अपि तु उद्गीतविद्या यदेव विद्यातः यदेव विद्यया नाम उद्गीतविद्यया इत्यर्थः। अपि तु उद्गीतविद्या यत्करोति तद्विद्यया इति नैव पदान्वयः।
यत् करोति तद्विद्यया इति पदे अन्वयः नास्ति। विद्यया यदेव विद्यया करोति इति अन्वयः। वाक्यमेव वर्तते खलु तत्र, यदेव विद्यया करोति इति। यत् विद्यया करोति ज्ञानेन करोति इत्यर्थः। तत् कुत्र? ज्ञानेन नाम बलाभिसन्देहितयुक्तस्य इति। ज्ञानेन करोति, किं करोति? उद्गीतविद्याया विद्यया तत् करोति इत्यर्थः। तत्रैव उद्गीतविद्या कर्मणः कृते अङ्गं भवति। सर्वत्रापि सा विद्या कर्मणः अङ्गं भवति इति नास्ति। नाम शाण्डिल्यविद्यया करोति इति न, एवं भूमविद्यया करोति इत्यपि न, केवलम् उद्गीतविद्यया करोति। यतोहि सा विद्या कर्माङ्गविद्या इति तद्विद्यायाः कृते एव तस्य वाक्यस्य अन्वयः। सार्वत्रिकी इत्येवं रूपेण अन्वयो नास्ति। परन्तु लोकेपि कदाचित् यदेव विद्यया करोति इत्येवं रूपेण यत्र क्वापि तस्य वाक्यस्य प्रयोगं कृत्वा वयं वदामः। परन्तु तत् जैमिन्याचार्यस्य मतानुगुणत्वेन रूपेण यद्यपि अन्वितं भवति, परन्तु बादरायणस्य अभिप्रायेण तु न भवत्येव इत्यभिप्रायः। कर्मानुष्ठानदर्शनं पश्यन्तु सार्वत्रिकेन यत्करोति विद्यया इति नास्ति। यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इत्येव तत्र पदान्वयः। विद्यया क्रियमाणस्य अन्यतो अवगतस्य वीर्यवत्तरत्वं प्रति साधनभावः अवगम्यते। नाम विद्यया क्रियमाणत्वं वीर्यवत्तरत्वं प्रति साधनभावं भवति। विद्या ज्ञानेन क्रियमाणं यद्भवति तत् वीर्यवत्तरं भवति इत्यर्थः। तत् कर्मणः विद्याङ्गं न भवति। कर्मणि यत् वीर्यवत्तरत्वं वर्तते तत्कृते एव विद्याङ्गं भवति। भवान् ज्ञात्वा करोति चेत् किं भवति? कर्म तु अनुतिष्ठति इति न, वीर्यवत्तरत्वप्राप्तिः भवति। नाम प्राबल्यं प्राप्यते। प्राबल्यस्य कृते एव विद्याङ्गा तत्र विद्याङ्गभूता। नाम कोऽर्थः? उद्गीतविद्यया करोति चेत् तत्कर्म प्रबलं भवति। नाम कोऽर्थः? फलप्रापकं भवति स्पष्टरूपेण अवश्यमेव इत्यर्थः। अतः वीर्यवत्तरत्वे एव उद्गीतविद्या अङ्गभूता, न तु कर्मणः अङ्गभूता। कर्मणि विद्यमानं यत् वीर्यवत्तरत्वं तत्कृते एतत् एषा विद्या उद्गीतविद्या अङ्गभूता भवति इत्येव तद्वाक्यं तत्र प्रकरणे तद्वाक्यम् उपपादयति इत्यर्थः इति। अन्यतो अवगतस्य वीर्यवत्तरत्वं प्रति साधनभावः अवगम्यते। यत्कर्म अन्यवाक्यात् अन्यप्रमाणात् अवगतं तत्र वीर्यवत्तरत्वप्राप्तिः अस्मात् भवति। अतः तत्कृते एव उद्गीतविद्या अङ्गभूता भवति इत्यर्थः। यदेव इति तत् कथं ज्ञायते इति चेत् यदेव इति प्रसिद्धवन्निर्देशात्, यत् इदानीम् अस्मिन् प्रकरणे प्रसिद्धम् इत्येवं रूपेण वर्तते तत्कृते इत्येवं रूपेण तत्र उपदेशात् स्पष्टरूपेण कीर्तनात्। अन्यतो अवगतिर्हि उद्गीतमुपासीत इति सन्निहितोद्गीतविद्यायाः। अन्यतः अवगतिः अन्यतो अवगतस्य इत्युक्तं खलु। अन्यवाक्यात् अवगतस्य कस्य? कर्मणः। अन्यवाक्यात् प्रमाणात् अवगतस्य कर्मणः एषा उद्गीतविद्या अङ्गभूता भवति इति खलु। अतः अन्यतो अवगतिर्हि अन्यस्मात् वाक्यात् अवगतिः इति कथं ज्ञायते इति चेत् उद्गीतमुपासीत इत्येवं रूपेण यत् वाक्यमागतं तस्मात् वाक्यादेव इदम् अवगतं भवति इत्यर्थः। इति सन्निहित उद्गीतविद्यायाः परस्तात् अवगतिः ज्ञानम् इत्यर्थः। विभागश्चतवत्
तत् अग्रिमे वर्गे आलोकयामः। राधे कृष्ण।